द्वितीयः सर्गः परिषदनुमोदनं। ततः परिषदं सर्वामामन्त्र्यवसुधाधिपः हितमुद्धर्षणं चैवमुवाच प्रतिथं वचः। तुन्दुभिस्वनकल्पेन गम्भीरेणानुनादिता स्वरेण महता राजा जीमूत इव नादयन् राजलक्षणयुक्तेन कान्तेनानुपमेन च उवाच रसयुक्तेन स्वरेण नृपतिर्नृपान् विदितं भवतामेतद्यथा मे राज्यमुत्तमम् पूर्वकैर्मम राजेन्द्रैः सुतवत् परिपालितं सोऽहमिक्ष्वाकुभिः सर्वैः नरेन्द्रैः परिपालितं श्रेयसा योक्तुकामोऽस्मि सुखार्हमखिलं जगत् मयाप्याचरितं पूर्वैः पन्थानमनुगच्छता प्रजा नित्यमनिन्द्रेण यथा शक्त्यभिरक्षिता इदं शरीरं लोकस्य कृत्स्नस्य चरता हितं पाण्डरस्यातपत्रस्य छायायाञ्चरितं मया प्राप्य वर्षसहस्राणि बहून्यायुंश्च जीवतः जीर्णास्यास्य शरीरस्य विश्रान्तिमभिरोचये राजा प्रभावजुष्टां हि दुर्वहामजितेन्द्रियैः परिश्रान्तोऽस्मि वा लोकस्य गुर्वीं धर्मधुरं वहन् सोऽहं विश्रामयिच्छामि रामं कृत्वा प्रजाहिते सन्निष्कृष्टातिमान् सर्वान् अनुमान्यद्विजर्षभान् अनुजातो हिमान् सर्वैर्गुणैर्ज्येष्ठो ममात्मजः पुरन्दरसमो वीर्ये रामः परपुरञ्जयः तञ्चन्द्रमिव पुष्येण युक्तं धर्मभृतां वरं यौवराज्येण योक्तास्मि प्रीतः पुरुषपुङ्गवम् अनुरूपः स वैनाथो लक्ष्मीवान् लक्ष्मणाग्रजः त्रैलोक्यमपि नाथेन येन स्यान्नाथवत्तरम् अनेन श्रेयसा सद्यः संयोक्षैवमिमां महीं गतक्लेशो भविष्यामि सुते तस्मिन्निवेश्य वै यदीदं मेनुरूपार्थं मया साधु सुमन्त्रितं भवन्तो मेनुमन्यन्तां कथं वा करवाण्यहं यदप्येषा मम प्रीतिर्हितमन्यद्विचिन्त्यताम् अन्या मध्यस्थचिन्ता हि विमर्दाभ्यधिकोदया इति ब्रुवन्तं मुदिताः प्रत्यनन्दन् नृपं वृष्टिमन्तं महामेघं नर्दन्त इव बर्हिणः स्निग्धो नुनादी सञ्जज्ञे तत्तहर्षसमीरितः जनोघोद्धुष्टसन्नादो मेदिनीं कम्पयन्निव तस्य धर्मार्थविदुषो भावमाज्ञाय सर्वशः ब्राह्मणा जनमुख्याश्च पौरजानपदैः सह समेत्य मन्त्रयित्वा तु समातागतबुद्धयः ऊचुश्च मनसा ज्ञात्वा वृद्धं दशरथं नृपम् अनेकवर्षसाहस्रो वृद्धस्त्वमसि पार्थिव स रामं युवराजानमभिषिञ्च स्वपार्थिवम् इच्छामो हि महाबाहुं रघुवीरं महाबलं गजेन महतायान्तं रामं छत्रवृताननम् इति तद्वचनं श्रुत्वा राजा तेषां मनःप्रियम् अजानन्निव जिज्ञासुरिदं वचनमब्रवीत् श्रुत्वैव वचनं यन्मे राघवं पतिमिच्छथ राजानः संशयोऽयं मे किमिदं ब्रूत तत्त्वतः कथन्नु मयि धर्मेण पृथिवीमनुशासति भवन्तो द्रष्टुमिच्छन्ति युवराजं ममात्मजं ते तमूचुर्महात्मानं पौरजानपदैः सह बहवो नृपकल्याणा गुणाः पुत्रस्य सन्ति ते गुणान् गुणवतो देवदेवकल्पस्य धीमतः प्रियानानन्दनान् कृत्स्नान् प्रवक्ष्यामोद्यतान् शृणु दिव्यैर्गुणैः शक्रसमो रामः सत्यपराक्रमः इक्ष्वाकुभ्योऽपि सर्वेभ्यो ह्यतिरेको विशाम्पते रामः सत्पुरुषो लोके सत्यधर्मपरायणः साक्षाद्रामाद्विनिर्वृत्तो धर्मश्चापि श्रिया सह प्रजासुखत्वे चन्द्रस्य वसुधायाः क्षमागुणैः बुद्ध्या बृहस्पतेस्तुल्यो वीर्ये साक्षाच्छचीपतेः धर्मज्ञः सत्यसन्धश्च शीलवाननसूयकः क्षान्तः सान्त्वित्वा श्लक्ष्णः कृतज्ञो विजितेन्द्रियः मृदुश्च स्थिरचित्तश्च सदा भव्योऽनसूयकः प्रियवादी च भूतानां सत्यवादी च राघवः बहुश्रुतानां वृद्धानां ब्राह्मणानामुपासिता तेनास्येह तुला कीर्तिर्यशस्तेजश्च वर्धते देवासुरमनुष्याणां सर्वास्त्रेषु विशारदः सम्यग्विद्याद्वतस्नातो यथावत्साङ्गवेदवित् गान्धर्वे च भविश्रेष्ठ बभूव भरताग्रजः कल्याणाभिजनः साधुरधीनात्मा महामतिः द्विजैरभिविनीतश्च श्रेष्ठैः धर्मार्थनैपुणैः
यदा व्रजति सङ्ग्रामं ग्रामार्थे नगरस्य वा गत्वा सौमित्रिसहितो नाविजित्य निवर्तते सङ्ग्रामात् पुनरागम्य कुञ्जरेण रथेन वा पौरान् स्वजनविन्नित्यं कुशलं परिपृच्छति पुत्रेष्वग्निषु दारेषु प्रेष्यशिष्यगणेषु च निखिलेनानुपूर्व्या च पिता पुत्रानिवौरसान् शुश्रूषन्ते च वक्शिष्याः कच्चित् कर्मसु दंशिताः इति नः पुरुषव्याघ्रः सदा रामोऽभिभाषते व्यसनेषु मनुष्याणां भृशं भवति दुःखितः उत्सवेषु च सर्वेषु पितेव परितुष्यति सत्यवादी महेश्वासो वृद्धसेवी जितेन्द्रियः स्मितपूर्वाभिभाषी च धर्मं सर्वात्मनाश्रितः सम्यग्योक्ता श्रेयसाञ्च न विगृह्य कथारुचिः उत्तरोत्तरयुक्तौ च वक्ता वाचस्पतिर्यथा सभ्रूरायत ताम्राक्षः साक्षाद्विष्णुरिव स्वयं रामो लोकाभिरामोऽयं शौर्यवीर्यपराक्रमैः प्रजापालनसंयुक्तो नरागोपहतेन्द्रियः शक्तस्त्रैलोक्यमाप्येको भोक्तुं किन्नु महीमिमां नास्य क्रोधः प्रसादश्च निरर्थोऽस्ति कदाचन हन्त्येव नियमाद्वध्या नवध्येषु न कुप्यति युनक्त्यर्थैः प्रहृष्टश्च तमसो यत्र तुष्यति शान्तैः सर्वप्रजाकान्तैः प्रीतिसञ्जननैर्नृणां गुणैर्विरोचते रामो दीप्तः सूर्य इवांशुभिः तमेवङ्गुणसम्पन्नं रामं सत्यपराक्रमं लोकपालोपमं नाथमकामयत मेदिनी वत्सश्रेयसि जातस्ते दिष्ट्या सौ तव राघव दिष्ट्या पुत्रगुणैर्युक्तो मारीच इव काश्यपः बलमारोग्यमायुश्च रामस्य विदितात्मनः देवासुरमनुष्येषु गन्धर्वेषु उरगेषु च आशंसन्ते जनाः सर्वे राष्ट्रे पुरवरे यथा आभ्यन्तरश्च बाह्यश्च पौरजानपदो जनः स्त्रियो वृद्धास्तरुण्यश्च सायं प्रातः समाहिताः सर्वान् देवान् नमस्यन्ति रामस्यार्थे मनस्विनः तेषां तद्याचितन्तेव त्वत्प्रसादात् समृद्ध्यतां राममिन्दीवरश्यामं सर्वशत्रुनिबर्हणां पश्यामो यौवराज्यस्थं तव राजोत्तमात्मजं तन्देवदेवोपमात्मजं ते सर्वस्य लोकस्य हिते निविष्टं हिताय नः क्षिप्रमुदारजुष्टं मुदाभिषेक्तुं मरदत्वमर्हसि।